ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। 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 ॐ
पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय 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 पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ
भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ
भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नः सूर्यप्रचोदयात्।
वीडियो को लाइक करें, चैनल को सब्सक्राइब करें और ज़्यादा से ज़्यादा शेयर करें।